माधवाय नमः माधवं मां पुनातु। ॐ नारायणाय नमः नारायणो मां पुनातु। गोविन्देति हस्तो प्रक्षाल्य गंगायै नमः यमुनायै नमः सरस्वत्यै नमः परम पवित्राय कावेर्यै नमो नमः। यजमान भावे स्वस्तिक मांगल्य तिलकं कुर्यात्। हरिः ओं स्वस्ति न इंद्रो वृद्धश्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु। कुशपवित्रे धारणम् गांठ बांधा बक्कल गांठ करे ना जरूरत गांठ बांधा कालक बांधी हाथ में कुछ पवित्र पहना दे गुरुदेव। ओम पवित्रेस्थो विषव्यो शबिदुर्वः वृषभः उत्तमानच्छद्रेण पवित्रेण सूर्यरश्मिभिः तस्य ते पवित्रपते पवित्रभूतस्य तत्कामः मुने तच्छकेयम्। हाथ में अक्षत पुष्प लेना है और सामने वाले ले लेकर भगवान के वेद मंत्र को श्रवण करना है कि हे वेद भगवान ऐसी कृपा करिए कि सब हमारे जीवन में मंगल ही मंगल हो। हरि ओम ओम स्वस्ति नः इंद्रो वृद्धश्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु। बृहस्पतिर्मरुतः वृष्णिमातरः सुभञ्जावानो विदधे कुजमयः अग्निज्वामनवः सूरकच्छसो विश्वेनो देवा अवसादमन्निः भद्रं कर्णेभिः शृणुयाम देवा भद्रं पश्येमाक्षभिर्यजत्राः स्थिरैरङ्गयस्तुष्टवागो ससनोभिर्वसेमहि देवहितं यदायुः अन्ते देवाय प्राणशक्राजरसन्तनो नाम्ना पुत्रासो यत्र विदरो भवन्ति मानो मध्यारिरीखतार्युर्गन्तो अदितिर्जौरदितिरन्तरिक्षमदितिर्माता सपिता सपुत्रः विश्वे देवाः अदितिर्जातमदितिर्जने त्वं द्यौः शान्तिरन्तरिक्षगो शान्तिः पृथिवी शान्तिरापः शान्तिरोषधयः शान्तिः वनस्पतयः शान्तिर्विश्वे देवाः शान्तिर्ब्रह्म शान्तिः सर्वगो शान्तिः शान्तिरेव शान्तिः सामा शान्तिरेधे यतो यतः समीहसे ततो नो अभयं गुरु सन्नः गुरुप्रजाभ्यो भयं नः वसुभ्यः विश्वानि देव सवितुर्दूरितानि परासुवः तन्मयासुवः। आरंभे कर्म निर्विघ्नास्तु शान्तिः शान्तिः शान्तिः।